नमस्कारः मित्राणि, सर्वे कथं सन्ति? अद्य वयं छात्रः कथं भवेत्, छात्रस्य लक्षणानि कानि इति अनेन सुभाषितेन ज्ञास्यामः। काकचेष्टा बकध्यानं श्वाननिद्रा तथैव च अल्पाहारी गृहत्यागी विद्यार्थी पञ्चलक्षणम्। अस्य सुभाषितस्य अर्थः भवति छात्रः कथं भवेत् इति। तत्र प्रथमं लक्षणं भवति काकचेष्टा, नाम काकः यथा सावधानः भवति तथैव छात्रः अपि नित्यम् अध्ययनप्रवृत्तः भवेत्। तथैव द्वितीयं लक्षणं भवति बकध्यानं, नाम यथा जले बकः एकाग्रचित्तेन मत्स्यं गृह्णाति तथैव विद्यार्थी अपि एकाग्रचित्तेन अध्ययनं कुर्यात्। पुनश्च तृतीयं लक्षणं भवति श्वाननिद्रा। श्वानः नाम शुनकः। शुनकः यथा अल्पनिद्रां करोति, जागरूकश्च भवति, तथैव छात्रः अपि अल्पनिद्रया सर्वाणि कार्याणि साधयेत्। तथैव चतुर्थं लक्षणं भवति अल्पाहारी, अर्थात् छात्रः अतिभोजनशीलः न भवेत्, यतोहि अध्ययनाय कष्टं भवति। अतः छात्रः अल्पभोजनं कुर्यात्, ततः मनः प्रसन्नं भवति, अध्ययनमपि सुलभं भवति। पुनश्च पञ्चमं लक्षणं भवति गृहत्यागी। गृहत्यागी नाम छात्रः गृहसुखेषु आसक्तः न भवेत्, तदा एव अध्ययनमेव मुख्यमिति चिन्तयति। इत्येवं छात्रस्य पञ्चलक्षणानि उक्तानि। अतः एतानि पञ्चलक्षणानि यस्मिन् छात्रे भवति सः एव सम्यक् अध्ययनं कर्तुं शक्नोति। अस्य सुभाषितस्य सारः भवति छात्रे एतानि पञ्चलक्षणानि भवेयुः। तानि पञ्चलक्षणानि कानि? काकचेष्टा, बकध्यानं, श्वाननिद्रा, अल्पाहारी, गृहत्यागी इति। धन्यवादाः।